ॐ श्री महालक्ष्मीये नमः श्री अष्टलक्ष्मीस्तोत्रम् सुमनस वन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणवन्दित मोक्षप्रदायनि मञ्जुलभाषिनि वेदनुते പങ്കജവാസിനി ദുപൂജിത സദ്ഗുണവർഷി ശിയുത്തെ ജയ ജയ ഹേമധുസൂദന കാമി ആദി ലക്ഷ്മി പരിപാ കാമിനി വൈദികരൂപിനി വേദമയേ ക്ഷീരസമുദ്ഭവ മംഗളരൂപിനി മന്ത്രനിവാസിനി മന്ത്രുത്തെ മംഗളദായ അംബുജവാസിനി ദഗണാശ്രിത पादयुते जय जय हेमधुसूदनकामिनि धान्यलक्ष्मि सदा पालय माम् जय वरवर्षिणि वैष्णविभार्गवि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रित पादयुते जय जय कामिनी धैर्यलक्ष्मि परिपालय मा जय जय दुर्गति नाशिनि कामिनि सर्वफलप्रद सहस्रमये रद परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजितसेवित तापनिवारिणि पादयुते जय जय हेमधुसूदनकामिनि गजलक्ष्मीरूपेण पालय माम् ऐकगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारदि लोकहितैषिनि स्वरसप्तभूषितगाननुते सकलसुरासुर देवमुनीश्वर मानववन्दित पादयुते जय जय हेमधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय माम् जय कमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्जित कुङ्कुमधुसर भूषितवासित वाद्यनुते कनकधरास्तुति वैभववन्दितशङ्करदेशिकमान्यपदे जय जय हेमधुसूदनकामिनि विजयलक्ष्मि सदा पालय मा प्रणत सुरेश्वरि भारति भार्गवि सोकविनासि मये मणिमयभूषित कर्णविभूषण शान्तिसमावृत सा हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रद हस्त तयुते जय जय हे मधुसूदनकामिन् विद्यालक्ष्मि सदपालय मा धीमि धिन्दीम, धीमि धिन्दीम, धुन्दुपिनाद सुपूर्णमये गुमघुम घु गुम घुङ्गुमघुङ्गुम शङ्कनिनादसुवाद्यनुते वेदपुराणेतिहास सुपूजित वैदिकमार्ग प्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मिरूपेण पालय मा फलश्रुति श्रुति श्लोकम् अष्टलक्ष्मी नमस्तुभ्यम वरदे कामरूपिनी विष्णु वक्षस्तला रूढे भक्त मोक्षप्रदायिनी शङ्क चक्र गदा हस्ते विश्वरूपिनी जयः जगन्मात्रे च मोहिञ्यै शुभमङ्गलम् ॐ श्रीमात्रे नमः स्वस्ति